ரி ஓம்ீமாராயணீமுர்வோத் தப்ப कालिन्यन्तद्वा तपस्यन् मीनव्राते स्नेहवान् भोगलोले मीनव्राते स्नेहवान् भोगलोले ताक्ष्यं साक्षादैक्षताग्रे कदाचित् ताक्ष्यं साक्षादैक्षताग्रे कदाचित् त्वेवोक्तः सौभरिर्नाम पूर्वम् काडिन्यन्तर्द्वादशाब्दम् तपस्यन् ेन स्नेहवान् भोगलोले तार्क्ष्यं साक्षादैक्षताग्रे कदाचित् त्वद्वाहं तं सक्षुधं तृक्षसूनुं त्वद्वाहं तं सक्षुदं दृक्षसूनु मीनं कञ्चिजक्षतं लक्षयन् सः मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शक्तवानत्र चेत्त्वं जन्तून् सप्तचित्रे शब्दवानत्र चेत्त्वं जन्तु भोक्ता जीवितं चापि मोक्ता भोक्ता जीवितं चापि मोक्ता त्वद्वाहं तं संक्षुधं त्रुक्षसूनुम् मीनम् कञ्चिजक्षतं लक्षयन् सः श्चित्ते शक्तवानत्र चेत्त्वम् जन्तु भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालियः श्वेलदर्पात् तस्मिन् काले कालियः क्ष्वेलदर्पात् सर्प कल्पितं भागमश्नन् सर्पारतेः कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा तेन क्रोधा त्वत्प त्वत्पदाम्भोजभाजा पक्षक्षिप्तस्तद्दुरापम् पक्षिप्तस्तद्दुरापम् प्रयोगात् तस्मिन् काले सर्पाराते कल्पितं भावमस्मिन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तस्तद्दुरापम् प्रयोगात् घोरे तस्मिन् सूरजा निरवासे घोरे तस्मिन् सूरजा निरवासे तीरे वृक्षा वीक्षताः श्वेलवेगात् तीरे वृक्षा वीक्षताः श्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् कारुण्यार्द्रं त्वन्मनस्तेन जातम् घोरे तस्मिन् सूरजा निरवासे ीरे वृक्षा विक्षताः क्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रम् त्वम् मनस्तेन जातम् काले तस्मिन्नेकदा मुक्त्वा काले तस्मिन्नेकदा क्षीरपाणिं मुक्त्वा याते यामुनं काननान्तं तं याते यामुनं काननान्तं त्वय्युद्धाम ग्रीष्म भीष्मोष्म तप्ता त्वय्युद्धाम ग्रीष्म गो गोपाला व्यापिबन् गोगोपाला व्यापिबन् क्ष्वेलतोयम् गो गो काले तस्मिन्नेकदा स्थिरपाणिम् मुक्त्वा याते ते यामुनं काननान्तम् त्वय्युद्धामग्रीष्म भीष्मोष्मतप्ता तप्ता गोगोपाला ीळतोऽयम् न्यज्जीवान् विच्युतान् क्ष्मातलेतान् न स्यज्जीवान् विच्युतान् क्ष्मातले तान् विश्वान् पश्यन् नच्युत त्वं दयार्द्रः विश्वान् पश्यन् नच्युत त्वं दयार्द्रः प्राप्योपान्तं जीवयामासिथ प्राप्योपान्तं जीवयामासिथ प्राप्यो पान्तं जीवयामासिथ द्राक् प्राप्योपान्तं पीयूषां पीयुषाम्भो वर्षिभिः श्रीकटाक्षैः पियुशाम्भो वशिभिः श्रीकटाक्षैः नस्य जीवान् विच्युतान् क्ष्मातले तान् विश्वान् पश्यन् अच्युत दयाद्रः प्राप्यो जीवयामासि तद्राक् शाम्भो वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्खाः सर्वाङ्गेष्वित्युत्थितगोपसङ्घाः दृष्ट्वा दृष्ट्वा अग्रे त्वां त्वत्कृतं तद्विदन्तस्त्वामालिङ्गन् दृष्ट नानाप्रभावाः तद्विदन्तस्त्वामालिङ्गन् दृष्ट नानाप्रभावाः किं किं जातो हर्षवर्षातिरेकः सर्वाण्येष्विद्युत्थिता गोपसङ्गाः दृष्ट्वाग्रे त्वाम् त्वकृतम् तद्विधम् तस्त्वामालिङ्गम् दृष्ट गावश्चैवं लब्धजीवाः क्षणेन गावश्चैवं लब्धजीवा स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागा सर्वतो हर्षबाष्पम् द्रागाववृवृः सर्वतो हर्षबाष्पम् व्यामुञ्चन्त्यो मन्दमुद्यन् व्यामुञ्चन्त्यो व्यामुन्त्यो मन्दमुद्यन् निनादाः गावश्चैवम् लब्धजीवाः क्षणेन स्वेतानन्दास्त्वाम् च दृष्ट्वा पुरस्तात् ्रागाववृ सर्वतो हर्षबाष्पं व्यामुन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नश्शरीरे रोमाञ्चोयं सर्वतो नशरीरे भूयस्यन्तः काचिदानन्दमूर्छा भूयस्यन्तः काचिदानन्दमूर्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्दे त्युक्तो आश्चर्योऽयम्वेलवेगो मुकुन्दे त्युक्तो गोपैर्नन्दितो वन्दितो भूः गोपैर्नन्दितो वन्दितो भूः रोमाञ्चोऽयं सर्वतो न शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देत्युक्तो गोपैर्नन्दितो वन्दितो भूः भक्तान् मुक्तजीवानपित्वम् एवं भक्तान् मुक्तजीवानपित्वम् मुग्धा पाङ्गैरस्तरोगांस्तनोषि मुग्धा पाङ्गैरस्तरोगां स्तनोषि तादृक् तादृभूतस्पितकारुण्यभूभूमा रोगार्पाया वायुगेहाधिवासा रोगात्पाया वायुगेहाधिवास वायुगेहा एवं भक्तान्मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगास्तनोषि ीतकारुण्यभूमा रोगात्पाया वायुदेहाधिपासा कालियोपाख्यानमानं एव नालगो दशमी समाप्तं नारायण नारायण गोविन्द श्रीमद् नारायण गोविन्द नारायण गो नारायण गोविन्द లక్ష్మీనారాయణ నారాయణ గోవింద హరి గోవిందరి